अथ श्रीमद्भागवत अंतर्गत गजेंद्र मोक्ष श्री शुकुवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मनुशिक्षितम्। गजेंद्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यदश्चेदं येनेदं यदस्वयं यो अस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यस्वात्मनीदं निजमायार्पितं क्वचित् विभातं क्व च तत्तिरोहितम् अविद्यदक्षाक्षुभयं तदीक्षते स आत्ममूलो अवतु मां परात्पर कालेन पञ्चमितेषु कृतश्नो लोकेषु पालेषु च सर्वहेतेषु तस्मात् तदा आसीद् घनं गम्भीरं यस्तस्य पारे विराजिते विभु न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः को अर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यया अनुक्रमणः समावतु दृदिक्षवो यस्य पदं सुमङ्गलं विमुक्तिसङ्गा मुनयः सुसाधव चरन्त्यलोकव्रतमं रणं वने भूतात्मभूताः सुहृदा समे गति न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्यय संभवाय यः स्वमायया तान्यनुकालं रक्षति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण्यविपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमान्माय महार्णवाय नमो अपवर्गाय परायणाय गुणारणच्छिन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि माद्रक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशीन सर्वतनु मन्भ्रनसि प्रतीत प्रत्यग्दशे भगवते बृहते नमस्ते आत्मात्मजाप्तग्रहवित्तजनेषु सक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहमव्ययं करोतु मेद हृदयो विमोक्षणम् यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहमव्ययं करोतु मे अद् हृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं
वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं त्वच्चरितं सुमङ्गलं गायन्त आनन्द समुद्रमग्नाः तमक्षरं ब्रह्म परमं परेशम् अव्यक्तम् आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फलव्या च कलया कृताः यथा अर्चिषो अग्ने सवितुर्गभस्तयो निर्यान्ति संयान्त्यस्रकृत्स्वरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनखानि शरीरसर्गाः सवे न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् न जन्तुः न अयं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेणाहमिहामुया किम् अन्तर्बहिश्चा व्रतये भयोन्या इच्छामि कालेन यस्य विप्लव तस्यात्मलोका वरणस्य मोक्षं सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसं विश्वात्मानम् अजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं असह्यवेग शक्तित्रयाय अखिलद्विगुणाय प्रपन्नपालाय दुरन्त्यशक्तये कदीन्द्रियाणां मनवाप्यवर्त्मने न अयं वेद स्वमात्मानं यच्छक्त्या हन्दियाहतं तं दुरत्यं माहात्म्यं भगवन्तं मितोऽस्म्यहं श्रीशुकवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविदामिमानाः नैते यतोपसपुनरखिलात्मकत्वात् तत्रा अखिल अमरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवास स्तोत्रं निशिम्य दिविजयः स संस्तुद्भिः छन्दोमयेन गरुडेन सूयमह्यमान चक्रायुधो अभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युबलेन गृहीत आर्तो दृष्ट्वा गुरुर्मति हरिं ख उपात्त चक्रम् सोऽन्तः सरस्युबलेन गृहीत आर्तो दृष्ट्वा गुरुर्मति हरिं ख उपात्त चक्रम् उपक्षिप्य साम्बुजकरं गिरिमाहकत् सोऽन्तः सरस्युबलेन गृहीत आर्तो दृष्ट्वा गुरुर्मति हरिं खौपात्त चक्रम् सोऽन्तः सरस्युबलेन गृहीत आर्तो दृष्ट्वा गुरुर्मति हरिं खौपात्त चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाहकृच्छा नारायण अखिल गुरो भगवान् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्यः सग्राहमाशु सरसः कृपयोज्जहारः ग्राहाद् विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमचु दुस्त्रियाणाम् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय
ॐ नमो भगवते वासुदेवाय।